सुक्त हरि ओम सहस्रशीर्षा पुरुषाः सहस्राक्ष सहस्रपात स भूमीन विश्वत ऋत्वातिष्ठत शाण्डगुलं पुरुषे वेदं सर्वयदभूत यच्च भव्येम उतामृतत्वस्य शानो यदेन्नेनातिरोहति एतावानस्य महिमा तो जयश्च पुरुषाः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भव उदित पुरुषाः पादस्यः भवत्पुन्नः ततो विश्वडकवेतक्रामत शासनान शनयभि तस्माद्विराळ जायते विराजो आदिपुरुषाः स जातो अतिरचित पश्चाद भूमिमतो पुराः एतपुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासि राज्यं ग्रीष्म इदमः शरदद्विहा तम यज्ञं बहिर्षि प्रोक्षणं पुरुषं जातं ग्रताः तेन देवा आयजन्त साध्याय ऋषेचे तस्मात् ज्ञात सर्वभूताः संवृतं पुरुषदाज्यं पुष्णुताचक्रे वायुव्या नारण्यान ग्रामश्चये तस्माद्य ज्ञात सर्वभूताः ऋचाः सामानि जज्ञिरे छन्दांशी जज्ञिरे तस्माद् जायत तस्मादश्वा अजायन्त एकेचोभया दत्ताः गावः जज्ञिरे तस्मात् जाता अजावया एतपुरुषं वेददुहा कतिदा वैकल्पयानि मुखं किमस्य कौ बाहु काउरु पादा उच्यते ब्राह्मणस्य मुखमासीद बाहुराजन्यकृतः उरु तदस्य यदवैश्य पदभ्यान शुद्रो अजायत चंद्रमा मनसो जातचक्षो सूर्यो अजायत मुखादीन्द्र चाग्निश्च प्राणाद्वायुरजायत नाभ्या असीदन्तरिक्षं श्रीष्णो देवो समवर्तत पदभ्यान भूमिर्दिशाः श्रोत्रात् तथा लोकान् कल्पयन् सप्तस्यासन परिधय स्त्रियः सप्तः समिधः कृताः देवायज्ञन्यं तन्माना अवन्दनं पुरुषं पशुं यज्ञेन यज्ञमेजन्त देवस्थानि धर्माणि प्रथमान्यासन तेहनाकं महिमान सचन्त यत्र पूर्वे साध्या सन्ति देवाः फलश्रुति हरि ओम अतो देवा अवन्तो नो यतो विष्णुविचक्रमे पृथिव्या सप्तधामभि इदं विष्णुविचक्रमे त्रेदानि ददे पदं समूहमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् विष्णुः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युजा सुखा तद् विष्णुः परमं पदं सदा पश्यन्ति सूर्याः दिवि चक्षुरा ततं तद् विप्रासो विपन्यो जागरवांस समिन्दते विष्णुर्यत परमं पदं शान्तिमन्त्र ओम देवस्य त्वासवितु प्रस्वेष्णुर्बाहुभ्यां पुष्णो हस्ताभ्या अग्निस्तेजसा सूर्यस्य वर्चस्य नसेन्द्रियेणाभिषञ्चाभि बलाय श्रिये यशसेन्नाद्याय ओम भूर्भुवस्वाहा अमृताभिषेकोस्तु शान्तिपुष्टितुष्टिशास्तु ओम शान्ति शान्ति शान्ति।